अथ त्रयोदशं दशकम् हिरण्याक्षं तावद्वरद चरन्तं सां पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरूचे नन्दन् धनुजमपि निन्दं स्तव बलं विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति स मुनिना दर्शितपथो भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृगयिति हसन्तं बहुतरैर्दुरुक्तैर्विध्यन्तम् दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्राशिरसि चकितां स्वे न पयोधावाधाय प्रसभमुदयुङ्क्ता मृदविधौ गदा पाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियत गटा रणलोकौत्सुक्यान्मिलति सुरसङ्घे धृतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिंस्तव खलु गदायां दिति भुवो गदाघाताद्भूमौ झटिति पतितायामहः भोः मृदु स्मेरायस्त्वं दनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि ततः शूलं कालप्रतिमरुषिदैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदं स्त्वां समतनोत् गलन्माये माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे वितथघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधीः महाकायः सोऽयं तव चरणपातप्रमथितो गलद्रक्तो वक्त्रादपतदृशिभिः तदा त्वामुद्दाम प्रमदभरविद्योतिहृदयाः मुनीन्द्राः सान्द्राभिः स्तुतिभिरनुवन्नध्वरतनुं त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषिघृतं चतुर्होतारोङ्घ्रौ सृगपि वदने चोदरयिडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसा विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते श्रीहरये नमः